इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी यूनाइटेड किंगडम इति देशस्य आधिकारिकयात्रायै लण्डन नगरं प्रति प्रस्थानम् अकरोत्। कार्यसूच्याञ्च स्वतन्त्र व्यापार समन्वयेन सह सुरक्षा शीर्षस्थाने स्तः। कोलाहलाधिक्येन संसदः उभयसदने श्वस्तनं यावत् स्थगिते। भारतेनोक्तं सीमापारतः आतङ्कवादस्य प्रवर्धकाणां राष्ट्राणाम् उपरि गभीरं मूल्यं दातव्यमिति। एशियन डेवलपमेंट बैंक इत्यस्य प्रतिवेदनानुसारम् अस्मिन् वित्तीयवर्षे 6.5% अधिकतया जीडीपी इत्यस्य वृद्ध्या सह भारतं द्रुतगत्या वर्धमाना प्रमुख अर्थव्यवस्था भविष्यति। अपि च क्रिकेट क्रीडायां भारत इंग्लैंड देशयोः मध्ये मैनचेस्टर नगरे महत्वपूर्णा चतुर्थी निकषस्पर्धा प्रचलति। भारतं विनयवहानिना 78 धावनाङ्कान् व्यरचयत्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी ब्रिटेन मालदीव देशयोः 4-दिवसीयायाम् आधिकारिकयात्रायां प्रस्थितवान्। यात्रायाः प्रथमचरणे सः यूके देशस्य समकक्षेण कीर स्टार्मर इत्यनेन सह चर्चां करिष्यति। सहैव हि किंग चार्ल्स III इत्यनेन सहापि मेलनं विधास्यति। वर्षानुवर्षेषु भारत यूके देशयोः ऐतिहासिकसम्बन्धः दृढः, बहुपक्षीयः, परस्पर लाभप्रदत्वेन च परिवर्तितोऽस्ति। उभौ देशौ उच्चस्तरीयं राजनैतिकं संवादमपि नैरन्तर्येण सम्पाद्यमानौ स्तः। स्वतन्त्रव्यापारसन्धिः FTA इत्यस्योपरि हस्ताक्षरानन्तरं सम्बन्धोऽयम् इतोपि दृढतरः भविष्यतीति अपेक्षते। सन्धौ व्यापाररक्षादीनि अनेकानि क्षेत्राणि सम्मिलितानि भविष्यन्ति। 14-2000 परं यूनाइटेड किंगडम देशं प्रति श्रीमोदिनः एषा चतुर्थी यात्रा अस्ति, यत्र सः स्वस्य ब्रिटिश समकक्षेण सह विस्तृतं संवादं करिष्यति। भारतीयप्रवासिनः अपि अद्य प्रधानमन्त्रिणं मोदीं मेलितुम् उत्सुकाः सन्ति। श्रीमोदी श्वः किंग चार्ल्स इत्यनेन सह सौजन्य मेलनं करिष्यति। आकाशवाणी इत्यनेन सह वार्तालापं कुर्वन् यूके इति देशे भारतस्य उच्चायुक्तः विक्रमकुमार दुरैस्वामी इत्येषः उक्तवान् यत् इयं यात्रा परस्परं लाभप्रदं भविष्यतीति अपेक्षते। This visit will give both leaders the opportunity to review the entire gamut of the bilateral relationship and discuss ways to strengthen it further, and also discuss issues that are of regional and global relevance. प्रवासस्य द्वितीये चरणे प्रधानमन्त्री मालदीव्स देशस्य राष्ट्रपतिनः मोहम्मद मुइजु इत्यस्य आमन्त्रणे जुलाई मासस्य 25-26 दिनाङ्कयोः मालदीव्स देशं यास्यति। यात्रावधौ श्रीमोदी द्वयोः देशयोः व्यापारनेतृभिः सहापि संवादं करिष्यति। विपक्षस्य स्वप्रतिवादानां घोषत्वेन अन्ववर्तनात् अद्य निरन्तरं तृतीयदिवसेऽपि उभयसदनयोः कार्याचरणानि स्थगितानि। ते बिहारराज्यस्य मतदातासूच्यां विशेषगहनसंशोधनस्य विषयेन सह अन्यविषयेषु च चर्चां कर्तुम् आग्रहं कुर्वन्तः आसन्। अद्य लोकराज्यसभयोः द्विवारं स्थगनम् अभवत्। अन्ततः दिनपर्यन्तं स्थगितम् अभवत्। लोकसभायां द्वयोः स्थगनयोर्मध्ये केन्द्रीय रेलमन्त्री अश्विनी वैष्णवः बिहारस्य रेल परियोजनानां विषये प्रश्नस्य उत्तरम् अददात्। भारतदेशः सीमापारात् आतङ्कवादस्य पोषकभूतानां राष्ट्राणाम् उपरि गभीरं मूल्यं धारयितुम् आवाहनम् अकरोत्। भारतस्य स्थायी प्रतिनिधिः P. हरीशः संयुक्तराष्ट्रसुरक्षापरिषदि अवदत् यत् अन्ताराष्ट्रियशान्तिं सुरक्षाञ्च प्रवर्धयितुम् आतङ्कवादं प्रति शून्यसहिष्णुता इत्यादीनां कानिचन मूलभूतसिद्धान्तानां सम्मानः आवश्यकः अस्तीति। सः पाकिस्तानं भारतीयलोकतन्त्रस्य विकासस्य च तुलनायां वैषम्ययुतः धर्मान्धतायां निमग्नः क्रमबद्धरूपेण ऋणमग्नग्राहकत्वेन च वर्णितवान्।
India launched Operation Sindoor, targeting terrorist camps in Pakistan and Pakistan-occupied Jammu and Kashmir, which was focused, measured, and non-escalatory in nature. On achieving its primary objectives, a cessation of military activities was directly concluded at the request of Pakistan. अमेरिका देशस्य राष्ट्रपतिना डोनाल्ड ट्रम्प इत्यस्य मध्यस्थतायाः विषये आरोपान् निराकृत्य संयुक्तराष्ट्रसङ्घे भारतस्य स्थायी प्रतिनिधिः अवदत् यत् प्राथमिकलक्ष्याणि प्राप्य ऑपरेशन सिन्दूर इति पाकिस्तानस्य आग्रहात् एव स्थगितमिति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। अद्य एशियन डेवलपमेंट बैंक इत्यनेन प्रकाशिते प्रतिवेदने उक्तं यत् भारतस्य अर्थव्यवस्था प्रमुख अर्थव्यवस्थासु द्रुतगत्या वर्धमाना भविष्यति। 25-20तमे वर्षे जीडीपी इत्यस्य वृद्धिः 6.5%, तदग्रिमे च वर्षे 0.2% अंकयोश्च वृद्धिः भविष्यतीति। भारतस्य विकासे शैक्षणिक प्रसारणे सांस्कृतिक संरक्षणे च प्रसारणस्य महत्वपूर्णां भूमिकां प्रकाशयितुम् अद्य सम्पूर्णे देशे राष्ट्रिय प्रसारण दिवसः आचर्यते। 27-अधिक-19विंशतितमवर्षस्य अस्मिन्नेव दिने इंडियन ब्रॉडकास्टिंग कंपनी इत्यस्य अधीने बॉम्बे इति स्थानकात् देशस्य प्रथमं रेडियो प्रसारणं प्रारब्धम्। 37-अधिक-19विंशतितमवर्षस्य च जून मासस्य 8मे दिनाङ्के भारतीय राज्य प्रसार सेवायाः नाम अखिल भारतीय रेडियो AIR इति पुनर्नामकरणं कृत्वा पश्चात् आकाशवाणी इति नाम प्राप्तम्। अस्मिन् अवसरे प्रसार भारती संस्थायाः अध्यक्षः नवनीत कुमार सहगलः अवदत् यत् वर्षानुवर्षेभ्यः शिक्षायाः सूचनानां मनोरञ्जनस्य च पोषणार्थम् आकाशवाणी महत्वपूर्णः साधनभूतोऽस्तीति। आकाशवाणी की 90 वर्ष की यह यात्रा किसी वट वृक्ष की तरह रही है, जिसकी जड़ें इतिहास में हैं और शाखाएं हमारे सपनों की साथ विस्तार पा रही हैं। 90 वर्ष में आकाशवाणी ने जो कुछ रचा वह एक प्रसारण नहीं है बल्कि एक संस्कृति की तरह है और ये भारत की सच्ची आत्मा की अभिव्यक्ति है, क्योंकि आकाशवाणी लगभग 23 भाषाओं में 182 बोलियों में प्रसारित करता है। दुनिया में कोई भी प्रसारण का ऐसा तंत्र नहीं है जो कि इतनी विविधता के साथ अपना संदेश आम जन तक पहुंचाता है। यह वही मंच है जिसने गांधी जी से लेकर टैगोर तक को आम आदमी तक पहुंचाया। प्रसार भारती इत्यस्य मुख्य कार्याध्यक्षः गौरव द्विवेदी अवदत् यत् 90 वर्षप्राचीना राष्ट्रिय परम्परारूपेण स्थापिता आकाशवाणी इदानीमपि प्रबलतया प्रासंगिकास्तीति। अत्रान्तरे आकाशवाणी महानिदेशिका डॉ प्रज्ञा पालिवाल गौर इत्येषा अकथयत् यत् यदा वयम् एतेषाम् ऐतिहासिक लक्ष्याणां समीपम् आगमिष्यामः तदा आकाशवाणी नवीकृता प्रासंगिका भविष्याय च सज्जा भवति। आकाशवाणी उत्तरतः दक्षिणं यावत् पूर्वतः पश्चिमं यावत् राष्ट्रस्य आत्माभिः सह वार्तालापं कुर्वन्ति जनान् सूचितुं शिक्षितुं मनोविनोदयितुं च तस्य बहुजनहिताय बहुजनसुखाय इति ध्येयवाक्यं सार्थकं करोति। भारतीय ऋतुविज्ञान विभागेन अद्य जम्मू कश्मीर लद्दाख गिलगित बाल्तिस्तान मुजफ्फराबाद इत्येतेषु प्रदेशेषु विद्युद्वायुभ्यां सह प्रचण्डतोतिप्रचण्डवृष्ट्यै नारङ्गसूचना दत्तास्ति। अनेनैव सह अद्य हरियाणा चण्डीगढ़ दिल्ली हिमाचलप्रदेश इत्यादिषु पृथक् पृथक् स्थानेषु प्रचण्डतः अतिप्रबलपर्यन्तवर्षायाः पूर्वानुमानं कृतमस्ति। इलेक्ट्रॉनिक्स तथा IT मन्त्री अश्विनी वैष्णवः अवदत् यत् भारते दृढ़ा सूचना तंत्रज्ञान पारिस्थितिकी अस्ति, या हि $250 बिलियन इत्यतोधिकस्य वार्षिक राज्यस्वस्य उत्पादनं करोति। अद्य लोकसभायाम् एकस्य प्रश्नस्य लिखितप्रत्युत्तरे श्री वैष्णवः अवदत् यत् 60 लक्षतोधिकेभ्यः जनेभ्यश्च वृत्त्यवसरं प्रददातीति। अन्ते क्रीडावार्तायां क्रिकेट क्रीडायां भारत इंग्लैंड देशयोर्मध्ये मैनचेस्टर नगरे महत्वपूर्णा चतुर्थी निकषस्पर्धा प्रचलति। यदा अन्तिमानि विवरणानि प्राप्तानि तावत् भारतं विनैव हानिना 78 धावनाङ्कान् व्यरचयत्। अन्ते मुख्य वार्ताः पुनरेकवारम्। प्रधानमन्त्री नरेन्द्र मोदी यूनाइटेड किंगडम इति देशस्य आधिकारिकयात्रायै लण्डन नगरं प्रति प्रस्थानम् अकरोत्। कार्यसूच्यां च स्वतन्त्र व्यापार समन्वयेन सह सुरक्षा शीर्षस्थाने स्तः इति वार्ताः।